महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रिजवतु। ओम श्री महासरस्वत्यै नमः। पूज्याय च राघवेन्द्राय सत्यधर्मरथाय च भजतां कल्पवृक्षाय नमतां कामधेनवे। श्री गुरुभ्यो नमः। हरिः ओम। पृथिवी माता प्रजापतिर्बन्धुः य एवास्मि स संयजे मा भैर्मा संविक्था मात्पाहि गुंसिषम् मा ते तेजोपक्रमीत भरतमुद्धरे मनुषिञ्च अवदानानि ते प्रत्यवदास्यामि। नमस्ते अस्तु मा माहि गुंसीः यदवदानानि ते वद्यन् विलोमागारशमात्मनः आज्येन प्रत्यनज्मेन च तत्त आप्यायतां पुनः अज्जाजोजममात्रात् आव्याधात् कृत्यतामिदम् मारूरुपामयज्ञस्य शुद्धस्विष्टमिदगुं हविः मनुना दृष्टां घृतपतीं मित्रावरुणसमीरितां दक्षिणार्धादसंविन्दन् अपत्यां मेखतो मुखाम् इडे भागञ्जुषस्वनः जिन्वगाजिन्वार्वतः तस्यास्ते भक्षिवानस्यामा सर्वात्मानः सर्वगणाः प्रज्ञपिन्वस्वा तततो मे माक्षादि कुर्वतो मे मोपतसत् दिशाङ्क्तिरसि दिशो मे कल्पन्तां मे दिशः दैवीश्च मानुषीश्च अहोरात्रे मे कल्पेताम् अर्धमासा मे कल्पन्ताम् मासा मे कल्पन्ताम् ऋतवो मे कल्पन्ताम् संवत्सरो मे कल्पताम् क्लृप्तिरसि कल्पतां मे आशानान्द्वाशाबालेभ्यः चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यः विदेम हविषावजम् भजतां भागी भागम् मा भागो भक्ता